अथ 15 सर्गः। अथ तस्य निनादन्तम् सुग्रीवस्य महात्मनः शुश्रावान्तः पुरगतो वाली भ्रातुरमर्षणः। श्रुत्वा तु तस्य निनदम् सर्वभूतप्रकम्पनम् मदश्चैकपदे नष्टः क्रोधश्चापादितो महान्। ततो रोषपरीताङ्गो वाली सकनकप्रभः उपरक्त इवादित्यः सद्यो निष्प्रभताङ्गतः। वाली दंष्ट्राकरालस्तु क्रोधाद्दीप्ताग्निलोचनः भात्युत्पतितपद्माभः समृणाल इव ह्रदः। शब्दम् दुर्मर्षणम् श्रुत्वा निष्पपात ततो हरिः वेगेन च पदन्यासैर्दारयन्निव मेदिनीम्। तम् तु तारा परिष्वज्य स्नेहाद्दर्शितसौहृदा उवाचत्रस्तसम्भ्रान्ता हितोदर्कमिदम् वचः। साधु क्रोधमिमम् वीरनदी वेगमिवागतम् शयनादुत्थितः काल्यम् त्यज भुक्तामिव स्रजम्। काल्यमेतेन सङ्ग्रामम् करिष्यसि च वानरा वीरते शत्रुबाहुल्यम् फल्गुता वा न विद्यते। सहसा तव निष्क्रामो मम तावन्न रोचते श्रूयतामभिधास्यामि यन्निमित्तम् निवार्यते। पूर्वमापतितः क्रोधात् सत्त्वामाह्वयते युधि निष्पत्य च निरस्तस्ते हन्यमानो दिशो गतः। त्वया तस्य निरस्तस्य पीडितस्य विशेषतः इहैत्य पुनराह्वानम् शङ्काम् जनयतीव मे। दर्पश्च व्यवसायश्च यादृशस्तस्य नर्दतः निनादस्य च संरम्भो नैतदल्पम् हि कारणम्। नासहायमहम् मन्ये सुग्रीवम् तमिहागतम् अवष्टब्धसहायश्च यमाश्रित्यैष गर्जति। प्रकृत्या निपुणश्चैव बुद्धिमांश्चैव वानरः नापरीक्षितवीर्येण सुग्रीवः सख्यमेष्यति। पूर्वमेव मया वीरश्रुतम् कथयतो वचः अङ्गदस्य कुमारस्य वक्ष्याम् यद्यहितम् वचः। अङ्गदस्तु कुमारोऽयम् वनान्तमुपनिर्गतः प्रवृत्त्यस्तेन कथिताचारैरासीन्निवेदिता। अयोध्याधिपतेः पुत्रौ शूरौ समरदुर्जयौ इक्ष्वाकूणाम् कुले जातौ प्रथितौ रामलक्ष्मणौ। सुग्रीवप्रियकामार्थम् प्राप्तौ तत्र दुरासदौ सते भ्रातुर्हि विख्यातः सहायो रणकर्मणि। रामः परबलामर्दी युगान्ताग्निरिवोत्थितः निवासवृक्षः साधूनामापन्नानाम् परागतिः। आर्तानाम् संश्रयश्चैव यशसश्चैकभाजनम् ज्ञानविज्ञानसम्पन्नो निदेशे निरतः पितुः। धातूनामिव शैलेन्द्रो गुणानामाकरो महान् तत्क्षमो न विरोधस्ते सहतेन महात्मना। दुर्जयेन प्रमेयेण रामेण रणकर्मसु शूरवक्ष्यामि ते किञ्चिन्न चेच्छाम्यभ्यसूयितुम्। श्रूयताम् क्रियताम् चैव तव वक्ष्यामि यद्धितम्। यौवराज्येन सुग्रीवम् तूर्णम् साध्वभिषेचय विग्रहम् मा कृथा वीरभ्रात्रा राजन्यवीयसा। अहम् हि ते क्षमम् मन्ये तेन रामेण सौहृदम्। सुग्रीवेण च सम्प्रीतिम् वैरमुत्सृज्य दूरतः लालनीयो हि ते भ्राता यवीयानेष वानरः। तत्र वासन्निहस्थो वा सर्वथा बन्धुरेव ते न हि तेन समम् बन्धुम् भुवि पश्यामि कञ्चन। दानमानादिसत्कारैः कुरुष्व प्रत्यनन्तरम् वैरमेतत्समुत्सृज्य तव पार्श्वे स तिष्ठतु। सुग्रीवो विपुलग्रीवो महाबन्धुर्मतस्तव भ्रातृसौहृदमालम्ब्य नान्या गतिरिहास्ति ते। यदि ते मत्प्रियम् कार्यम् यदि चावैषि माम् हिताम् याच्यमानः प्रियत्वेन साधुवाक्यम् कुरुष्व मे। प्रसीद पथ्यम् शृणु जल्पितम् हि मे न रोषमेवानुविधातुमर्हसि। क्षमो हि ते कौशलराजसूनुना न विग्रहः शक्रसमानतेजसा। तदा हि ताराहितमेव वाक्यम् तम् वालिनम् पथ्यमिदम् बभाषे। न रोचते तद्वचनम् मितस्य कालाभिपन्नस्य विनाशकाले
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 15 सर्गः।